ஓம் ஸ்ரீ குருப்யோ நமஹ. ஓம் ஸ்ரீ மகாபெரியவா போற்றி. தெய்வீக ஒலி அன்பர்கள் அனைவருக்கும் எனது நமஸ்காரங்கள். முன்னொரு காலத்தில் உலகனைத்தையும் வசீகரணம் செய்வதற்காக தேவர்களால் போற்றப்பட்டு ஸ்ரீ வாராகி தேவியை முன்னிட்டு எழுதப்பட்ட ஸ்தோத்திரம்தான் இந்த வஷ்யவாராகி ஸ்தோத்திரமாகும். அதர்வ சிரசில் கூறப்பட்டுள்ள இந்த ஸ்தோத்திரத்தை இன்று வெள்ளிக்கிழமையில் நீங்கள் கேட்க அனைத்து செல்வங்களும் உங்களை நோக்கி வசீகரணமாகும். உங்களை எதிர்த்த எதிரிகள் அனைவரும் கூட அடங்கி போகி உங்களுக்கு வசீகரணமாவார்கள். வாராகி தேவியின் மீது உள்ளன்போடும் பக்தியோடும் இந்த ஸ்தோத்திரத்தை நீங்கள் 3 முறை ஒரு நாள் கேட்டால் போரும். காலை, மதியம், மாலை என நடக்கவிருக்கும் அதிசயத்தை உங்களால் கணிக்கவே முடியாது. வாழ்க்கையின் உச்சத்துக்கே நீங்கள் செல்ல முடியும். செல்வங்கள் அனைத்தும் உங்களை தேடி வரும். மிக மிக சக்தி வாய்ந்த இந்த வஷ்யவாராகி மந்திரத்தை கொண்டுதான் தேவர்கள் அசுரர்களையும் அடக்கினர். வஷ்யவாராகி ஸ்தோத்திரத்தை கொண்டுதான் குபேரன் உலகனைத்தில் உள்ள செல்வங்களை வசீகரித்துக் கொண்டான். இந்த ஸ்தோத்திரத்தால் உங்கள் வியாபார விருத்தி அடையும். உங்களை நோக்கி தனாகர்ஷணம் நடக்கும். அதை நீங்கள் கண்கூடாக பார்க்க முடியும். பணவரவு அதிகரித்து உங்களுக்கு வெற்றியை கைகூட்டும் நல்ல நாட்கள் இதோ வந்து கொண்டிருக்கின்றன. அன்பர்களே, இந்த ஸ்தோத்திரத்தை உள்ளன்போடு கேட்டு மகிழுங்கள். ஓம் ஸ்ரீ வஷ்யவாராகி ஸ்தோத்திரம். அஸ்ய ஸ்ரீ வஷ்யவாராகி ஸ்தோத்திர மகாமந்திரஸ்ய நாரத ரிஷிஹி அனுஷ்டுப் சந்தஹ ஸ்ரீ வஷ்யவாராகி தேவதா I'm பீஜம் க்ளீம் சக்திஹ க்ளௌம் கீலகம் மம சர்வவசார்த்தே ஜபே விநியோகः. ஓம் நாரத ரிஷயே நம சிரசி अनुष्टुप् छन्दसे नमः मुखे वश्यवाराही देवतायै नमः हृदये ऐं बीजाय नमः गुह्ये क्लीं शक्तये नमः पादयोः ग्लौं कीलकाय नमः नाभौ मम सर्ववशार्थे जपे विनियोगाय नमः सर्वाङ्गे. ॐ ऐं अङ्गुष्ठाभ्यां नमः. ॐ क्लीं तर्जनीभ्यां नमः. ॐ ग्लौं मध्यमाभ्यां नमः. ॐ अश्वारूढा अनामिकाभ्यां नमः. ॐ सर्ववश्यवाराह्यै कनिष्ठिकाभ्यां नमः. ॐ मम सर्ववशङ्करि कुरु कुरु ठट् ठट् करतलकरपृष्ठाभ्यां नमः. ॐ ऐं हृदयाय नमः. ॐ क्लीं शिरसे स्वाहा. ॐ ग्लौं शिखायै वषट्. ॐ अश्वारूढा कवचाय हुम्. ॐ सर्ववश्यवाराह्यै नेत्रत्रयाय वौषट्. ॐ मम सर्ववशङ्करि कुरु कुरु ठट् ठट् अस्त्राय फट्. अथ ध्यानम्. तारे तारिणि देवि विश्वजननी प्रौढप्रतापान्विते तारे दिक्षु विपक्ष यक्षदलिनी वाचाचला वारुणी लक्ष्मीकारिणि कीर्तिधारिणि महा सौभाग्यसन्धायिनी रूपं देहि यशश्च देहि सततं वश्यं जगत्यावृतम्. अथ लमित्यादि पञ्चपूजाः. लं पृथिव्यात्मिकायै गन्धं परिकल्पयामि. अहं आकाशात्मिकायै पुष्पं परिकल्पयामि. यं वायुवात्मिकायै धूपं परिकल्पयामि. रं अग्न्यात्मिकायै दीपं परिकल्पयामि. वं अमृतात्मिकायै नैवेद्यं परिकल्पयामि. सं सर्वात्मिकायै सर्वोपचारान् परिकल्पयामि. अथ मन्त्रः. ॐ ऐं क्लीं ग्लौं अश्वारूढा सर्ववश्यवाराही मम सर्ववशङ्करि कुरु कुरु ठट् ठट्। अथ स्तोत्रम्। अश्वारूढे रक्तवर्णे स्मितसौम्यमुखाम्बुजे राज्यश्री सर्वजन्तूनां वशीकरणनासिके। वशीकरणकार्यार्थं पुरा देवेन निर्मितं तस्मात् वश्यवाराही सर्वान् मे वशमानय। यथा राजा महाज्ञानं वस्त्रं धान्यं महावसु मह्यं ददाति वाराही तथा त्वं वशमानय। अन्तर्बहिश्च मनसि व्यापारेषु सभासु च यथा मामेवं स्मरति तथा वश्यं वशं कुरु। चामरं दोलिकां छत्रं राजचिह्नानि यच्छति अभीष्टं सम्प्रदो राज्यं यथा देवि वशं कुरु। मन्मथस्मरणाद्रामा रतिर्यातु मया सह स्त्रीरत्नेषु महत्प्रेम तथा जनय कामदे। मृगपक्ष्यादयाः सर्वे मां दृष्ट्वा प्रेममोहिताः अनुगच्छति मामेव त्वत्प्रसादात् दयां कुरु। वशीकरणकार्यार्थं यत्र यत्र प्रयुञ्जति सम्मोहनार्थं वर्धित्वा तत्कार्यं तत्र कर्षय। वशमस्तीति चैवात्र वश्यकार्येषु दृश्यते तथा मां कुरु वाराही वश्यकार्यप्रदर्शय। वशीकरणबाणास्त्रं भक्त्या पद्धिनिवारणं तस्मात् वश्यवाराही जगत्सर्वं वशं कुरु। वश्यस्तोत्रमिदं देव्याः त्रिसन्ध्यं यः पठेन्नरः अभीष्टं प्राप्नुयाद् भक्तो रमां राज्यं यथापि वः। ॐ इति अथर्वशिखायां श्रीवश्यवाराही स्तोत्रं सम्पूर्णम्. ஸ்ரீ குருப்யோ நமஹ. மகாபெரியவா போற்றி. மிக்க நன்றி. இந்த ஸ்தோத்திரத்தால் உங்களுக்கு அனைத்து செல்வங்களும் வந்து நீடூழி நீங்கள் வாழ்வீர்களாக. ஸ்ரீ குருப்யோ நமஹ.